भद्रं पश्येमाक्षभिर्यजत्रः स्त्रीरङ्गैषष्टवांसस्तृणोभिः वशेमहितं यदायुः स्वस्ति न इन्द्रो वृद्धश्रवाः स्वस्ति न पूजो विश्ववेदः स्वस्ति नस्तार्क्ष्यो अरिष्टनेमिः स्वस्ति नो बृहस्पतिर्ददातु ओम शांति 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 आपोहिष्टामयोः वस्तानवूर्जेददातन महेरणाय चक्रशे यो श्रोतमोरदस्य भादे देहनः शरीरममादरः तस्मातरङ्गमाववो यस्य क्षयागजिन्वरा आपो जनयदा चनः स्नानं परिकल्पयामि जय भोल अन्नपूर्णमाता की जय भोल दुर्गा भवानी माई की जय पंचामृत स्नानं परिकल्पयेत् शुद्धोदक स्नानं समर्पयामि अथ पंचामृत अभिषेकम् वाटर తీసి వేరే దాంట్లో ओम श्री महान्नपूर्णाय नमः द्रव्याणि ओम जातवेदसे सुनवाम सोममारितियतो निदः दिवेदः सन परषति दुर्गानि सिन्धुं दुरितात्यग्निः तामग्निवर्णां तपसा ज्वलन्तीं वैरोचनीं कर्मफले चुजुष्टां दुर्गां देवीं शरणमहं प्रपद्ये सुधरसि तरसे नमः अग्ने त्वं तारयानव्योऽस्मान् स्वस्तिभिरति दुर्गानि विश्वा पुष्पपृथ्वीबहुलनवरुवी भवातोकागतनगागिष्णुयोः विश्वानिनो दुर्गाः जातवेदः सिन्धुन्ननावदुरिताख्यर्जिपर्षिः अग्ने अत्रिवन्मनानस कृणानो अस्माकं भोज्यविद तनूनां कृतनादिदगुं सहमानमुग्रमग्निगुं हुवेम परमात्सधस्तात् सन परिषदति दुर्गानि विश्वाक्षामधेवो अतिदुरिताख्यग्निः प्रत्नोषिकमिड्यो अध्वरेषु सनाच्छहोता नव्यात्तसत्सि स्वांसा आग्नेतनुवं विप्रयस्माभ्यन्ततो भगमायजस्व गोभिर्युक्तमयोधो निजिक्तं तवेन्द्रः विष्णोरणसन्तरे मनाकस्य पृष्ठमपि संवासानो वैष्णवीं लोकैहमाधयन्तां कात्यायनाय विद्महे कन्याकुमारि धीमहि तन्नो शक्तिः प्रचोदयात् पंचामृतभिषेकं समर्पयामि जय भोल भवानी माता की जय भोल महान्नपूर्णमाई की जय नारिक्षेत्रं ओम या प्रणीर्या पलागाष्टपुष्पिणीः बृहस्पतिप्रसूष्टा नो मन्त्रन्त्वगं हसः पंचामृतानि स्वस्ति न इन्द्रो वृद्धश्रवा स्वस्ति न पूषो